द्रव्याणि विन्यसेत् होमद्रव्याणि विन्यसेत् ॐ देवीं वादमदनयन्त देवास्तां विश्वरूपा पसवो वदन्ति सा नो मन्द्रेश मूर्धन्धुहाना धेनुर्वागस्मानुपसुष्टुतैतो करेक्ट अडियन हाँ, यस। अयमुहूर्तः शुभमुहूर्तोऽस्तु गुरुपरम्परा प्रार्थना ब्रह्मादीनां गुरुं पूर्वम् इन्दिरा गृहमेधिनम् पाञ्चरात्रप्रवक्तारम् वन्दे नारायणं प्रभुम् विश्वक्सेनं तथा तार्क्ष्यम् भरद्वाजं कपिञ्जलम् वसिष्ठादिमुनिं वन्दे पाञ्चरात्रप्रवर्तकान् சொல்லிட்டாடியே மேற்கொண்டு हाँ। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्यद्विरतवक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीः पतेङ्ग्रियुगं तेङ्ग्रियुगं स्मरामि तेङ्घ्रियुगं स्मरामि। तेङ्ग्रियुगं स्मरामि यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूति ध्रुवा नीतिर्मतिर्मम स्मृते सकलकल्याण भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां कृतिस्थो भगवान् मङ्गलायतनो हरिः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषमिन्दीव येषमिन्दीवरस्यामो हृदयस्थो जनार्दनः आपदामहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीलक्ष्मीनारायणाभ्यां नमः ॐ सीतारामाभ्यां नमः ॐ श्रीभूमिनीला समेत श्रीवेङ्कटेश्वर स्वामिने नमः ॐ सुदर्शनपाञ्चजन्याभ्यां नमः ॐ श्रीमदनन्तगरुडविश्वक्सेनादि भक्तपरिवारेभ्यो नमः ॐ श्रीचण्डादिद्वारपालकेभ्यो नमः ॐ श्रीकेशवादिचतुर्विंशतिमूर्तिभ्यो नमः ॐ श्रीपराङ्कुशपरकालयामुनमुनियतिवरादि पूर्वाचार्येभ्यो नमः ॐ ॐ सर्वेभ्यः श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमः इति नमस्कारं कुर्यात् हस्तौ प्रक्षाल्य आचमनं कुर्यात् आचम्य ॐ अच्युताय नमः ॐ अनन्ताय नमः ॐ गोविन्दाय नमः ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः
पवित्रपाणिः त्रिप्राणानायम्य ॐ पृथिव्या पृष्ठऋषिः कूर्मो देवता सुतलं छन्दः आसने विनियोगः ॐ अनन्ता अनन्ताशयनाय नमः ॐ प्रणवस्य परब्रह्मर्षिः परमात्मा देवता देवी गायत्री छन्दः प्राणायामे विनियोगः प्राणायामत्रयं प्रणवेन कुर्यात् प्रणवेन रेचकं षोडशमात्राभिः पूरकं द्वात्रिंशत् मात्राभिः कुम्भकं चतुष्टाधिमात्राभिः रेचकं च पुनः षोडशमात्राभिः कुर्यात् सङ्कल्पः ॐ गोविन्द गोविन्द चतुष्षष्टिमात्राभिः। चतुष्षष्टिमात्राभिः करेक्ट् अडिये हाँ। रेचकं च पुनः षोडशमात्राभिः कुर्यात् सङ्कल्पः ॐ श्री गोविन्द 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 शुभाभ्युदार्तं च शुभे शोभने मङ्गले मुहूर्ते श्रीमहाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्रीश्वेतवराहकल्पे ऐवस्वतमन्वन्तरे कलियुगे प्रथमे पादे अत्र पृथिव्यां जम्बूद्वीपे भारतवर्षे भरतखण्डे सकाब्धे मेरोर्दक्षिणे दिग्भागे श्रीरङ्गस्तयोर्दिक्प्रदेशे गङ्गा कावेर्योर्मध्यदेशे शोभनस्थले समस्तदेवता भगवद्भागवताचार्यसन्निधौ अस्मिन् वर्तमान व्यवहारिकचान्द्रमाने श्रीनामसंवत्सरे अयने ऋतौ मासे पक्षे तिथौ वासरे नक्षत्रे शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायामस्यां शुभधितौ भगवदाज्ञया कैङ्गर्यरूपम् अस्य श्री सीता लक्ष्मण हनुमत्समेत श्रीरामचन्द्रस्वामिनः कृपया श्रीमद्वेदमार्गप्रतिष्ठापनाचार्य उभयवेदान्ताचार्य प्रवर्तकराचार्याणां श्रीवराह यतिवराह अरे आचार्य சொல்லிக்கிறது हाँ இல்லையே हाँ करेक्ट। अरे मंगलाम सुपूर्वकम श्रीमद् वराह रामानुज श्रीराम श्रीमद् यामुनमुनि अदृत श्रीमद् रामानुज श्रीमन्नाथमुनि यामुनमुनि रामानुजमुनि इति अरे मुनित्रय श्रीमन्नाथ मुनि रामन मुनि रामादि मुनित्रयाणि मंगलाचरणपूर्वकम विश्वास विश्वम विश्वसाम्यर्थम सर्वसम समृद्ध्यर्थम संकल्पित द्वादशोष्टिसहितः द्वादशान्निक அது அந்த இடத்துல வந்து இந்த எது சொல்றோமோ அது அன்னைக்கு அன்னைக்கு अड़े अड़ेन अदा सहस्रकुण्डात्मक श्री लक्ष्मी नारायण महायाग कर्मणि दिवसे वासुदेव संकर्षण प्रद्युम्न अनिरुद्ध पुरुष सत्य अच्युत अनंत आवसत्य कुंडे प्रातः काले अथवा सायंकाले अग्नि आराधनं करिष्यामि इति संकल्प्य भगवतो बलेन भगवतो वीर्येण भगवतः तेजसः भगवतः कर्मणः भगवतः कर्म करिष्यामि इति बलमन्त्रमनुसन्धाय ॐ भगवानेव सुनीयाम्य स्वरूपस्थितिप्रवृत्ति स्वशेषैकरसेन अनेनात्मना स्वार्थस्वतृप्तभावेन कल्याणतमात्मनौ प्रातः सायमाराधन कर्मणा अखिल परिजन परिष्ठदान्वितं स्वात्मानं स्वयमेव प्रीतुं कारयितुम् उपक्रमते इति हरि सात्विकत्यागमनुसन्धाय इति सात्विहत्यागमनसन्धाय स्वस्य मन्त्रन्यासं कुर्यात्
स्वस्यमन्त्रन्यासं कुर्या स्वस्यमन्त्रन्यासं कुर्या स्वस्यमन्त्रन्यासं कुर्यात्। अथ योगमुद्रां बद्ध्वा अत योगमुद्रां बद्ध्वा नाभिकन्दे स्थितम् नाभिकन्ते स्थितं स्थितं वेद्याकारम् स्थितं वेद्याकारं चतुरश्रम् चतुरस्रं धूम्रवर्णम् धूम्रवर्णं वायुबीजम् वायुबीजं नाभिकन्दे स्थितं वेद्याकारं चतुरस्रं धूम्रवर्णं वायुबीजम् नाभिकन्तं स्थितं वेद्याकारं चतुरस्रं धूम्रवर्णं वायुबीजम् ॐ नाभिकन्दं स्थितं वेद्याकारं चतुरस्रं धूम्रवर्णं वायुबीजम् ॐ यम् ओ ना अदि ॐ सरि नाभि यमिति ध्यात्वा ॐ ॐ यम् इति ध्यात्वा ॐ यम् इति ध्यात्वा ॐ यम् इति ध्यात्वा अथ योगमुद्रां बद्ध्वा अथ नाभिकन्दे योगम् स्थितं वेद्याकारं चतुरस्रं धूम्रवर्णं वायुबीजम् ॐ यम् इति ध्यात्वा अथ योगमुद्रां बन्त्वा नाभिकन्दं स्थितं वेद्याकारं चतुरस्रं नाभिकन्दे स्थितम् नाभिकन्दे स्थितं वेद्याकारं चतुरस्रं धूम्रवर्णं वायुबीजम् ॐ यम् इति ध्यात्वा अथ योगमुद्रां बद्ध्वा नाभिकन्ते स्थितं वेद्याकारं चतुरस्रं धूम्रवर्णं वायुबीजम् ॐ यम् इति ध्यात्वा अथ योगमुद्रां बद्ध्वा नाभिकन्ते स्थितं वेद्याकारं चतुरस्रं धूम्रवर्णं वायुबीजम् ॐ यम् इति ध्यात्वा तज्जेन वायुना तज्जेन वायुना देहपाप्मानं शोषयामि देहपात्मानं शोषयामि तज्जेन वायुना देहपाप्मानं शोषयामि तज्जेन वायुना देहपात्मानं शोषयामि तज्जेन वायुना देहपात्मानं शोषयामि इति सात्विकत्यागमनुसन्धाय स्वस्य मन्त्रन्यासं कुर्यात् अथ इति सात् योगमुद्रां बद्ध्वा नाभिकन्दे स्थितं वेद्याकारं चतुरस्रं धूम्रवर्णं वायुबीजम् ॐ यम् इति ध्यात्वा तज्जेन वायुना देहपाप्मानं शोषयामि इति सात्विकत्यागमनुसन्धाय स्वस्य मन्त्रन्यासं कुर्यात् अथ योगमुद्रां भक्त्वा नाभिकन्ते स्थितं वेद्याकारं चतुरस्रं धूम्रवर्णं वायुबीजम् ॐ यम् इति ध्यात्वा तज्जनेन वायुना देहपात्मानं शोषयामि इति सात्वेहत्यागमनुसन्धाय स्वस्य मन्त्रन्यासं कुर्यात् अथ योगमुद्रां भक्त्वा नाभिकन्ते स्थितं वेद्याकारं चतुरस्रं धूम्रवर्णं
वायुबीजम् ॐ इति ध्यात्वा ॐ यम् तज्जे इति ॐ यम् इति ध्यात्वा तज्जेन वायुना देहपात्मानं शोषयामि इति सात्विकत्यागमनुसन्धाय स्वस्य मन्त्रन्यासं कुर्यात्। अत योगमुद्रां भक्त्वा नाभिगन्ते स्थितं वेद्याकारं चतुरश्रं धूम्रवर्णं वायुबीजम् ॐ यम् इति ध्यात्वा तज्जने वा तज्जने वायुना देहपात्मानं तच्चेन तज्जेन वायुना देहपात्मानं शोषयामि। हृदम्बुजे स्थितं त्रिकोणम् कृतं भुजे स्थितं कृतं भुजे स्थितं त्रिकोणम् कृतं भुजे स्थितं त्रिकोणम् रक्तवर्णम् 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 अग्निबीजम् रक्तवर्णम् अग्निबीजम् ॐ रम् इति ध्यात्वा ॐ रम् इति ध्यात्वा ॐ रम् इति ध्यात्वा ॐ रम् इति ध्यात्वा त्रिकोणं रक्तवर्णम् अग्निबीजम् ॐ रम् इति ध्यात्वा अरे कृतभुजे त्रिकोणत्लुंडది त्रिकोणम् त्रिकोणं रक्तवर्णम् अग्निबीजम् ॐ रम् इति ध्यात्वा त्रिकोणं रक्तवर्णम् अग्निबीजम् ॐ रम् इति ध्यात्वा त्रिकोणं रक्तवर्णम् अग्निबीजम् ॐ रम् इति ध्यात्वा हृदम्बुजे स्थितं त्रिकोणं रक्तवर्णम् अग्निबीजम् ॐ रम् इति ध्यात्वा ऋतम्बुजे स्थितं त्रिकोणं रक्तवर्णम् अग्निबीजम् ॐ रम् इति ध्यात्वा कृतम्बुजे स्थितं त्रिकोणं रक्तवर्णम् अग्निबीजम् ॐ रम् इति ध्यात्वा कृतम्बुजे स्थितं त्रिकोणं रक्तवर्णम् अग्निबीजम् ॐ रम् इति ध्यात्वा तदुत्थवह्निज्वालाभिः तदुत्वन्निज्वालाभिः तदुत्तवह्निज्वालाभिः तदुत्तवह्निज्वालाभिः देहकल्मषं दाहयामि देहकल्मषं दाहयामि देहकल्मषं दाहयामि देहकल्मषं दाहयामि देहकल् तदुत्थवह्निज्वालाभिः देहकल्मषं दाहयामि तदुत्तवह्निज्वालाभिः देहकल्मषं दाहयामि तदुत्तवह्निज्वालाभिः देहकल्मषं दाहयामि तदुत्तवह्निज्वालाभिः देहकल्मषं दाहयामि हृदम्बुजे स्थितं त्रिकोणं रक्तवर्णं वह्निबीजम् ॐ रम् इति ध्यात्वा तदुत्थवह्निज्वालाभिः देहकल्मषं दाहयामि कृतं भुजे स्थितं त्रिकोणं रक्तवर्णम् अग्निबीजम् ॐ रम् इति ध्यात्वा तदुत्तवह्निज्वालाभिः देहकल्मषं दाहयामि कृतं भुजे स्थितं त्रिकोणं रक्तवर्णम् अग्निबीजम् ॐ रम् इति ध्यात्वा तदुत्तवह्निज्वालाभिः देहकल्मषं दाहयामि कृतं भुजे स्थितं त्रिकोणं रक्तवर्णम् अग्निबीजम् ॐ रम् इति ध्यात्वा तदुत्तवह्निज्वालाभिः देहकल्मषं दाहयामि अथ योगमुद्रां बद्ध्वा अथ नाभिकन्दे योगमुद्रा स्थितं वेद्याकारं चतुरस्रं
धूम्रवर्णं वायुबीजम् ॐ यम् इति ध्यात्वा तज्जेन वायुना देहपाप्मानं शोषयामि तदुपरि हृदम्बुजे स्थितं तदुपरि निषेधकोणः तदुपरि अरे हृदम्बुजे स्थितं त्रिकोणं तदुपरि रक्तवर्णं वह्निबीजम् अग्निबीजम् ॐ रम् इति ध्यात्वा तदुत्था वह्निज्वालाभिः देहकल्मषं दाहयामि अत योगमुद्रां बत्वा नाभिगन्तं स्थितं नाभिगन्धे वेद्याकार नाभिगन्ते स्थितं वेद्याकारं चतुरस्रं धूम्रवर्णं वायुबीजम् ॐ यम् इति ध्यात्वा तज्जने वायुना तज्जेन देहपात्मा तज्जेन वायुना देहपात्मानं शोषयामि तदुपरि कृतयं तदुपरि कृतं भुजे स्थितं त्रिकोणं रक्तवर्णम् अग्निबीजम् ॐ ब्रह्म इति ध्यात्वा तदुत्तवह्निज्वालाभिः देहकल्मषं दाहयामि वातयोगमुद्रां भत्वा नाभिकन्ते स्थितं वेद्याकारं चतुरस्रं धूम्रवर्णं वायुबीजम् ॐ यम् इति ध्यात्वा तज्जेन वायुना देहपात्मानं शोषयामि तदुपरि कृतं भुजे स्थितं त्रिकोणं रक्तवर्णम् अग्निबीजम् ॐ ब्रह्म इति ध्यात्वा तदुत्तवह्निज्वालाभिः देहकल्मिषं दाहयामि अधयोगमुद्रां हत्वा नाभिकन्ते स्थितं वेद्याकारं चतुरश्वं धूम्रवर्णं वायुबीजम् ॐ यम् इति ध्यात्वा तज्जेन वायुना देहपात्मानं शोषयामि तदुपरि शोषयामि अडिये பிராக்கெட்ல சோஷயித்வான்னு போட்டுக்கோம் அப்போ அதோட சோஷணம் ஆகி ததுபரி அப்படின்னு வரலாம் அப்போ சரி போடும் तदुपरि शोषयामि சோஷயித்வான்னு போட்டுக்கோம் अडिये ஒரே நிமிஷம் शोषयामिக்கு முன்னாடி அடியே शोषयित्वा சோஷயாமி ஆறுதோ அங்கே பிராக்கெட்ல சோஷயித்வா போட்டுக்கோம் அது ஒன்றும் சொல்லலாம் இது ஒன்றும் சொல்லலாம் शोषयित्वा ஆ, ததுபரி எழுதுக்கோங்க तदुपरि कृतयं भुजे स्थितं त्रिकोणं ஹிருதம்புஜே हृदं भुजे स्थितं त्रिकोणं रक्तवर्णम् अग्निबीजम् ॐ ब्रह्म इति ध्यात्वा तदुत्तवह्निज्वालाभिः देहकल्मिषं दाहयामि தாஹயித்வா போட்டுக்கோங்க பிராக்கெட்ல दाहयित्वा அதுக்கப்புறம் நெக்ஸ்ட் அங்கே கண்டே ஸ்திதம் இருக்கு அங்கேயும் ததுபரி போட்டுக்கோம் तदुपरि कण्ठे स्थितं चतुरस्रम् तदुपरि कण्ठे स्थितं चतुरस्रं तदुपरि कण्ठे स्थितं चतुरस्रं तदुपरि कण्ठे स्थितं चतुरस्रम् पीतवर्णं माहेन्द्रबीजम् पीतवर्णं माहेन्द्रबीजं पीतवर्णं माहेन्द्रबीजं पीतवर्णं माहेन्द्रबीजम् ॐ लम् इति ध्यात्वा ॐ लम् इति ध्यात्वा ॐ लम् इति ध्यात्वा ॐ लम् इति ध्यात्वा तदुपरि कण्ठे स्थितं चतुरस्रं पीतवर्णं माहेन्द्रबीजम् ॐ लम् इति ध्यात्वा तदुपरि कण्ठे स्थितं चतुरस्रं पीतवर्णं माहेन्द्रबीजम् ॐ लम् इति ध्यात्वा तदुपरि कण्ठे स्थितं चतुरस्रं पीतवर्णं माहेन्द्रबीजम् ॐ लम् इति ध्यात्वा तदुपरि कण्ठे स्थितं चतुरस्रं पीतवर्णं माहेन्द्रबीजम् ॐ लम् इति ध्यात्वा तदुत्थवायुना
तदुत्तवायुना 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 उत्थितम् उत्थितमग्निं स्तम्भयित्वा उत्थितमग्निं स्तम्भयित्वा हम्म, उत्थितमग्निं स्तम्भयित्वा उत्थितमग्निं स्तम्भयित्वा तदुत्थवायुना उत्थितमग्निं स्तम्भयित्वा तदुत्तवायुना उत्थितमग्निं स्तम्भयित्वा तद् तदुत्तवायुना उत्थितमग्निं स्तम्भयित्वा तदुत्तवायुना उत्थितमग्निं स्तम्भयित्वा तदुत्थ अंग्यो महाप्राण उत्थितमग्निम अंग्यो महाप्राण अरे तदुत्थ तदुत्थवायुना उत्थितमग्निं स्तम्भयित्वा तदुपरि तदुत्थ कंठे तदुपरि कंठे स्थितं चतुरश्रं पीतवर्णं माहेन्द्रबीजम् ॐ लं इति ध्यात्वा तदुत्थवायुना उत्थितमग्निं स्तम्भयित्वा तदुपरि कण्ठे स्थितं चतुरश्वं पीतवर्णं माहेन्द्रबीजम् ॐ लम् इति ध्यात्वा तदुत्थवायुना उत्थितमग्निं स्तम्भयित्वा तदुपरि कण्ठे स्थितं चतुरश्वं पीतवर्णं माहेन्द्रबीजम् ॐ लम् इति ध्यात्वा तदुत्थवायुना उत्थितमग्निं स्तम्भयित्वा तदुपरि कण्ठे स्थितं चतुरश्वं पीतवर्णं माहेन्द्रबीजम् ॐ लम् इति ध्यात्वा तदुत्थवायुना उत्थितमग्निं स्तम्भयित्वा हम्म, मूर्धास्तदुपरि मूर्धास्थम् तदुपरि मूर्धास्तम् तदुपरि मूर्धास्तम् तदुपरि मूर्धस् अरे मूर्धा विसर्ग தானே அடியே मूर्धस्थमुशल मूर्धास्तमुशल तदुपरि मूर्धास्तं वृत्ताकारम् वृत्ताकारम् वृत्ताकारं तदुपरि मूर्धस्तां वृत्ताकारं तदुपरि मूर्धस्तां वृत्ताकारम् स्फटिकवर्णम् स्फटिकवर्णं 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 वारुणबीजम् वारुणबीजं तदुपरि मूर्धस्थं वृत्ताकारं स्फटिकवर्णं वारुणबीजम् तदुपरि मूर्धास्तं वृत्ताकारं स्फटिक स्फटिकवर्णं वारुणबीजम् तदुपरि मूर्धस्तां वृत्ताकारं स्फटिकवर्णं वारुणबीजम् तदुपरि मूर्धस्तां वृत्ताकारं स्फटिकवर्णं वारुणबीजम् वारुणबीजम् ॐ वम् इति ध्यात्वा ॐ वम् इति ध्यात्वा ॐ वम् इति ध्यात्वा ॐ वम् इति ध्यात्वा तदुपरि मूर्धस्थं वृत्ताकारं स्फटिकवर्णं वारुणबीजम् ॐ वम् इति ध्यात्वा तदुपरि मूर्धस्तां वृत्ताकारं स्फटिकवर्णं वारुणबीजम् ॐ वम् इति ध्यात्वा तदुपरि मूर्धस्तां वृत्ताकारं स्फटिकवर्णं वारुणबीजम् ॐ वम् इति ध्यात्वा तदुपरि मूर्धस्तां वृत्ताकारं स्फटिकवर्णं वारुणबीजम् ॐ इति ध्यात्वा
तज्जामृताम्भसा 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 आपादतलमस्तकम् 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 देहं क्षालयेत् देहं क्षालयेत् देहं क्षालयेत् देहं क्षालयेत् दे देहं क्षालयेत् तज्जामृताम्भसा आपादतलमस्तकम् देहं क्षालयेत् तज्जामृताम्भसा आ आपाद आपादतलमस्तकं देहं क्षालयेत् तज्जामृतं वसा आप तज्जामृताम्बसा आपादतलमस्तकं देहं क्षालयेत् तज्जामृतं वसा आपादतलमस्तकं देहं क्षालयेत् तदुपरि मूर्धस्थं वृत्ताकारं स्फटिकवर्णं वारुणबीजम् ॐ वम् इति ध्यात्वा तज्जामृताम्भसा आपादतलमस्तकं देहं क्षालयित्वा क्षालयेत् तदुपरिमूर्धस्थामृत्ताकारं स्फटिकवर्णं वारुणबीजम् ॐ वं विदिध्यात्वा आपातलमस्तकं देह आपादतलमस्तकम् आपादतलमस्तकं देहं क्षालयेत् तदुपरि मूर्धस्थां वृत्ताकारं ऊर्ध्वस्थं स्फटिकवर्णं वारुणबीजं ॐ वं इति ध्यात्वा आपातलमस्तकं देहं क्षालयेत् तदुपरि मूर्धस्थां वृत्ताकारं स्फटिकवर्णं वारुणबीजम् ॐ वं इति ध्यात्वा तज्जामृताम्बसाः देहं क्षालयेत् तदुपरि कण्ठे स्थितं चतुरस्रं पीतवर्णं महमाहेन्द्रबीजम् ॐ लं इति ध्यात्वा तदुत्थे तदुत्थवायुना तदुत्थवायुना उत्थितमग्निं स्तम्भयित्वा तदुपरि मूर्धस्थं वृत्ताकारं स्फटिकवर्णं वारुणबीजम् ॐ वम् इति ध्यात्वा तज्जामृताम्भसा देहपाप्मानम् आपादतलमस्तकं देहं क्षालयेत् तदुपरि कण्ठे स्थितं चतुरश्रं कण्ठे पीतवर्णं स्थितं ठे कण्ठे स्थितं चतुरश्रं पीतवर्णं माहेन्द्रबीजम् ॐ लम् इति ध्यात्वा तदुत्थवायुना उत्थितमग्निं स्तम्भयामि स्तम्भयित्वा स्तम्भयि स्तम्भयित्वा तदुपरि मूर्धस्तां वृत्ताकारं स्फटिकवर्णं वारुणबीजम् ॐ वं इति ध्यात्वा तज्जामृताम्बसाः पातलमस्तकं देहं क्षालयेत् तदुपरि कण्ठे स्थितं चतुरस्रं पीतवर्णं माहेन्द्रबीजम् ॐ लम् इति ध्यात्वा तदु तदुत्थवायुना उत्थितमग्निं स्तम्भ्वा
तदुपरि मूर्धस्तां वृत्ताकारं स्फटिकवर्णं वारुणबीजं वोम्बम् इति ध्यात्वा तज्जामृताम्बसाः पातलमस्तकं देहं क्षालयेत् तदुपरि कण्ठे स्थितं चतुरस्रं पीतवर्णं माहेन्द्रबीजम् ओम्लम् इति ध्यात्वा तदुत्थवायुना उत्थितमग्निं स्तम्भयित्वा तदुपरि मूर्धस्तां वृत्ताकारं स्फटिकवर्णं वारुणबीजं बोम्बम् इति ध्यात्वा तज्जामृताम्बसाः पातलमस्तकं देहं क्षालयेत् हम्म। अथ योगमुद्रां बद्ध्वा नाभिकुञ्जे योगमुद्रा स्थितं शृणु। अडे अथ योगमुद्रां अथ भक्त्वा महाप्राण। अथ योगमुद्रां भक्त्वा नाभिकन्ते स्थितं वेद्याकारं चतुरस्रं धूमवर्णं वायुबीजम् ॐ यम् इति ध्यात्वा तज्जेन वायुना देहमात्मानं शोषयित्वा तदुपरि कृतयं तदुपरि कृतं भुजे स्थितं त्रिकोणं रक्तवर्णम् अग्निबीजम् ॐ रम् इति ध्यात्वा तदुत्थवह्निज्वालाभिः देहकल्मषं दाहयित्वा तदुपरि कण्ठे स्थितं चतुरस्रं पीतवर्णं माहेन्द्रबीजम् ॐ लम् इति ध्यात्वा तदुत्थवायुना उत्थितमग्निं स्तम्भयित्वा तदुपरि मूर्धस्तां वृत्ताकारं स्फटिकवर्णं वारुणबीजम् ॐ बम् इति ध्यात्वा तज्जामृताम्बसाः आपातलमस्तकं देहं क्षालयेत् अथ योगमुद्रां भक्त्वा नाभिकन्ते स्थितं वेद्याकारं चतुरस्रं धूम्रवर्णं वायुबीजं ॐ यम् इति ध्यात्वा तज्जेन वायुना देहमात्मानं शोषयित्वा तदुपरि कृतं भुजे स्थितं त्रिकोणं रक्तवर्णम् अग्निबीजम् ॐ रम् इति ध्यात्वा तदुत्थ तदुत्थ वह्निज्वालाभिः देहकल्मषं दाहयित्वा तदुपरि कण्ठे स्थितं चतुरस्रं पीतवर्णं माहेन्द्रबीजम् ॐ लम् इति ध्यात्वा तदुत्थवायुना उत्थितमग्निं स्तम्भयित्वा तदुपरि मूर्धस्तां वृत्ताकारं स्फटिकवर्णं वारुणबीजम् ॐ बम् इति ध्यात्वा तज्जामृता तज्जामृताम्बसाः पातलमस्तकं देहं क्षालयेत् अथ योगमुद्रां भक्त्वा नाभिकन्ते स्थितं वेद्याकारं चतुरस्रं धूम्रवर्णं वायुबीजम्